अष्टमोऽध्याय ध्यानम् अं अरुणाङ्करुणातरङ्गिताक्षीं घृतपाशाङ्कुशबाणचापहस्ताम् अणिमादिभिरावृतां मयूखे रहमित्येव विभावये भवानीम्। ॐ ऋषिरुवाच चण्डे च निहते दैत्ये मुण्डे च विनिपातिते बहुलेषु सैन्येषु क्षयितेष्वसुरेश्वर अथ कोपपराधीन चेतः शुम्भ प्रतापवान् उद्योगं सर्वसैन्यानां दैत्यानामादिदेश अद्य सर्वबलैर्दैत्याः षडशीतिरुदायुधाः कम्बूनां च तुरशीतिर्निर्यान्तो स्वबलैर्वृताः कोटिवीर्याणि 50 दशूराणां कुलानि वे 100 कुलानि धूम्राणां निर्गच्छन्तु मम अज्ञया कालकादुर्हयदा मौर्याः कालकेयास्तथासुराः युद्धाय सज्जा निर्यान्तु यज्ञया त्वरिता मम इत्याज्ञाप्य सुरपतिः शुम्भोभैरवशासनः निर्जगाम महासैन्य सहस्रैर्बहुभिर्व्रत आयान्तां चण्डिका दृष्ट्वा तत्सैन्यमतिभीषणं जास्वने पूरयामास धरणीगगान्तरम् ततः सिंहो महानादमतिवक्रतवान् नृप घण्टास्वने न तन्नादमम्बिका चोपबम्भ्रं हयत धनुर्जासिं हघण्टानां नादापुरी तदिङ्मुखा निनादैर्भीषणे काली जिज्ञे विस्तारितानना तं निनादमुपश्रुत्य दैत्यसैन्यश्चतुर्दिशं देवी सिंहस्तथा काली सरोषे परिवारिताः एतस्मिन्नन्तरे भूप विनाशाय सुरद्विषं भवायामरसिंहाना मतिवीर्यबलान्विताः ब्रह्मेश गुहविष्णूनां ततेन्द्रस्य च शक्तयः शरीरेभ्यो विनिष्क्रम्य तद्रूपेश्चण्डिकाम्ययो यस्य देवस्य यथा भूष अणवाहनं तद्वदेव हि तच्चक्ति रसूरान् योद्धुमाययो हंसयुक्तविमानाग्रे साक्ष्यसूत्रकमण्डलुम् आयाताब्रह्मणः शक्तिर्ब्रह्माणि सा विधीयते माहेश्वरी वृषारूढा त्रिशूलवरधारिणी महाहिवलया प्राप्ता चन्द्ररेखा विभूषणा कौमारी शक्तिहस्ता च मयूरवरवाहना यद्युमभ्याययो दैत्या नम्बिका गुहरूपिणी तथैव वैष्णवी समस्थिता शङ्खचक्रगदासारङ्ग खड्गहस्ताभयुपाययो यज्ञवाराहमतुलं रूपं यापि व्रतो हरेः शक्तिः साप्याययो तत्र वाराहिं बिभ्रति तनु नारसिंही नरसिंहस्य बिभ्रति सदृशं वपुः प्राप्ता तत्र सटाक्षेप्य अक्षिप्तनक्षत्रसंहते वज्रहस्ता तथैवेन्द्री गजराजो परिस्थिता प्राप्ता सहस्रनयना यथा शक्रस्तथैव सा ततः परिव्रतस्ताभिरीशानो देवशक्तिभिः हन्यतां सुराः शीघ्रं मम प्रीत्या आह चण्डिकां ततो देवी शरीरात् विनिष्क्रान्तातिभीषणा चण्डिका शक्तिरतयुग्रा शिवा शतनिनादिनी सा चाहधूम्रजटिलमीशानमपराजिताः दूतत्वं गच्छ भगवन् पाशर्वं
शुम्भ निशुम्भयोः ब्रूहि शुम्भं निशुम्भं च दानवावतिगर्वितो ये चान्ये दानवास्तत्र युद्धाय समुपस्थिताः त्रैलोक्यमिन्द्रोलभतां देवाः सन्तु हविर्भुजः यूयं प्रया तपातालं यदि जीवितुमिच्छत बलाबले पादथ चेद् भवन्तो युद्धकाङ्क्षिणः तदा गच्छ तत्र पयन्तु मिच्छिवः पीशिते नवः यतो नियुक्तोदोत्तेन तया देवा शिवः वयं शिवदूती लोके अस्मिमस् ततः साख्यातिमागता तेऽपि श्रुत्वा वचो देव्याः सर्वाख्यातं महासुराः अमर्षापूरिता जग्मुर्यत्र कात्यायनी स्थिता ततः प्रथमवेवाग्रे शरशक्त्यष्टिवृष्टभिः ववर्षुरुदधतामर्षास तां देवीमरारयः सा च तान् प्रहितान् बाणैः शूलशक्तिपरश्वदान् चिच्छेदलीलया आधमात् धनुर्मुक्तेर्महेषुभिः तस्याग्रतस्तथा काली शूलपातविदारितान् खड्वाङ्गपोथितामश्चारीन् कुर्वत्येव्यचरत तदा कमण्डलु जल अक्षेप हतवीर्यान् हतौजसः ब्रह्माणि च करोच शत्रून् येन स्मधावति माहेश्वरी त्रिशूलेन तथा चक्रे अणवैष्णवी दैत्याय जगानकौमारी तथा शक्त्यातिकोपना इन्द्रिकुलीशपातेन शतशो दैत्यदानवाः पेतुर्विदारिता पृथिव्यां रुधिरोगप्रवर्षिणः तुण्डप्रहारविध्वस्ता द्रष्ट्राग्र तव अक्षसः वाराहमूतर्यान्यपतमश्चक्रेण च विदारिताः नखैर्विदारितां चान्यान् भक्षयन्ति महासुरान् नारसिंही चचाराजो नानापूर्णदिगम्बरा चण्डाटः शेरशूराः शिवदूत्य पेतुः पृथिव्यां पतितामश्च खादात्थसात्तदा इति मात्रगणं क्रुद्धं मर्दयन्तं महासुरान् दृष्ट्वा यूपायैर्विविधैर्नेषुर्देवा ऋषेनिकाः पलायन् परान् दृष्ट्वा दैत्यान् मात्रगणार्दितान् यद्युमव्याययो क्रुद्धो रक्तबीजो महासुरः रक्तबिन्दुर्यदा भूमौ पतति यस्य शरीरतः समुत्पतति मेदिन्यां तत्प्रमाणस्तदासुरः युयुधे स गदापाणिरिन्द्रशक्त्या महासुरः ततस्तेन्द्री स वज्रेण रक्तबीजमताडयत कुलेशेन हतस्यासु बहुश्रुश्रावशोणितम् समुततस्थुः ततो योधास्तद्रूपास्तत्पराक्रमाः यावन्तः पतितास्तस्य शरीराद्रक्तबिन्दवः तावन्तः पुरुषा जातास्तदवीर्यबलविक्रमाः ते चापि युयुधुस्तत्र पुरुषारक्तसम्भवाः समं मात्रभिरत्युग्रशस्त्रपातातिभीषणं पुनश्च वज्रपातेन अक्षतमस्य शिरो यदा ववाहरक्तं पुरुषास्ततो जाताः सहस्रशः वैष्णवी समरे चैनं चक्रेणाभिजगानः
गदया ताडयामास ऐन्द्रितामसुरेश्वरं वैष्णवी च क्रभिन्नस्य रुधिरस्त्रावसंभवेः सहस्रशो जगद्व्याप्तं तत्प्रमाणैर्महासुरैः शक्त्या जगानकौमारी वाराही च तथासिना माहेश्वरी त्रिशूलेन रक्तबीजं महासुरं स चापि गदयादित्यः सर्वा एव हनत् पृथक् मात्रः कोपसमाविष्टो रक्तबीजो महासुरः तस्य हतस्य बहुधा शक्तिशूला दिविर्भुवि पपातयो वेरकतो घस तेन संयच्छ तसो असुराः त्रेश्चासुरा स्रगसम्भूते रसुरेः सकलं जगत् व्याप्तमासीत् ततो देवा भयमाजमुरोत्तमं तान् विष्णान् सुरान् दृष्ट्वा चण्डिका प्राहसत्वरा उवाच कालीं चामुण्डे विस्तृणं वदनं कुरु मचस्त्रपातसम्भूतान् रक्तबिन्दून् महासुरान् रक्तबिन्दोः प्रतीच्छ त्वं वक्त्रे अणाने न वेगिना भक्षयन्ति चररणे तदुत्पन्नान् महासुरान् एवमेष अक्षयं दैत्यः अक्षीणरक्तो गमिष्यति भक्ष्यमाणास्तवयाचोग्रा न चोत्पश्यन्ति चापरे इत्युक्त्वा तां ततो देवी शूलेनाभिजगानतं मुखेन कालीजग्रहे रक्तबीजस्य शोणितं ततो असावा जगानाथ गदया तत्र चण्डिकां न चास्या वेदनां चक्रे गदापातो अल्पिकामपि तस्या हतस्य देहातु बहुश्रुश्रावणशोणितं यतस ततस तद्वक्त्रेण चामुण्डा सम्प्रतिच्छति मुखे समुद्गतायै रक्तपातान् महासुरः तामश्च खादा चामुण्डा पपोतस्य च शोणितं देवी शूले नवद्रेण बाणैरसिभिरष्टिभिः जगानरक्तबीजं तं चामुण्डापि तशोणितं सपपात महीपृष्ठे शस्त्रसङ्गसमाहतः निरक्तश्च महीपाल रक्तबीजो महासुरः ततस्ते हर्षमतुलमवापुस्त्रीदृशान्नृप तेषां मात्र गणो जातो ननर्दासं मदोदधतः। ओम जय जय मार्कंडेय पुराणे श्रावणिके मूलमन्त्रे सत्या सन्तु यजमानस्य कामः अष्टमोऽध्यायः।